हरि ओम श्री गुरुभ्यो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वेलकम टू सेशन 26 ऑफ श्री विष्णु सहस्रनामम लर्निंग सेशंस। इन दिस सेशन फर्स्ट वी विल रिव्यू व्हाट वी हैव लर्नड इन द प्रीवियस सेशन। So please sing along with me. Shubhango loka sarangah sutantustantu vardhanah indra karma mahakarma krita karma kritagamah उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविज्जयी सुवर्णबिन्दुरक्षः क्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः। Excellent work. Now let's get started with session 26. In this session, first I will say one to two words. Please repeat after me. सहस्रार्चिः सप्त तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद् भयनाशनः अणुबृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः
धनुर्धरो धनुर्वेदो दंडो दमयितादमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्ववान् सात्विकः सत्यः सत्यधर्म परायणः। अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः। Excellent work. Now let's do that one more time, one to two words. First I will say, please repeat after me. Sahasrarchih Saptajihvah Saptaidhah Saptavahanah अमूर्तिरनघोचिन्त्यो भयकृद् भयनाशनः। अणुबृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत् कथितो योगी योगीशः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दंडो दमयितादमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्ववान् सात्विकः सत्यः सत्यधर्म परायणः। अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः।
Great work. Now let's try to do one sentence at a time. First, I will say, please repeat after me. Sahasrarchih saptajihvah saptaidhah saptavahanah. अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः Excellent work. Now let's do the verses together. Please sing along with me. Sahasrarchih saptajihvah saptaidhah saptavahanah amurtiranagho chintyo bhayakridbhayanashanah अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः
धनुर्धरो धनुर्वेदो दंडो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः. Excellent. With this we will conclude session 26 of Sri Vishnu Sahasranamam learning sessions. Let's meet again in session 27. Sri Gurubhyo Namaha. Sarvam Sri Krishna Arpanamastu.